देवी स्वस्तिरस्तु न स्वस्तिर्मार्जेभ्यूर्ध्वम् षण्णोऽस्तु जिपदे यं चतुष्पदेवादोऽश्च सा जानानजने अभेदस्मा रदा गदा विराजो भस्मादस्मा

चार्यविरचिता कालभैरवाष्टकम् देवराजसेव्यमानपावनाङ्गि पङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरम् कृपाकरम् योगि वृन्दवन्दितं दिगम्बरं काशिका भजे भानुकोटिभास्मरं भवाब्तारकं परं नीलकण्ठभीप्सितार्धदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिका पुराधिनाथ भजे शङ्कपाशदण्डपाणिमादिकारणं श्यामकायवादिदेवमक्षरं निरामयं भीम विक्रमं प्रभुं विचित्रताण्डवप्रियं काशिका भजे भुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवत्सलं स्थिरं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशोभिताङ्गनिर्मलं काशिका कम् नित्यमद्वितीयमिष्ट दैवतं निरञ्जनम् मृत्युदर्पनाशनं कराल दंशभूषणम् काशिका पुराधिनाथकाल भैरवं भजे पट्टहास भिन्न पद्मजाण्डकोश दृष्टिपात नष्ट पापजालमुग्रशासनम् अष्टसिद्धि

पात नष्ट पाप जालमुग्रशासनम् अष्टसिद्धिदायकम् कपाल का मालिकाधरम् काशिका पुराधिनाथ काल भैरवं भजे भूतसङ्घनायकम् विशाल कीर्तिदायकम् काशीवासि लोक पुण्य पाप शोधकं विभुम् नीतिमार्ग कोविदं पुरातनं शिका कालभैरवं भजे कालभैरवाष्टकम् मनोहरं। ये मनोहरम् ज्ञानमुक्तिसाधकं विचित्र पुण्यवर्धनम् शोकमोहलोभदैन्यकोपतापनाशनम् ते ಕ್ಷೇತ್ರ ಸ್ವಾಮಿ ದೇವಸ್ಥಾನ ಹೊಸಕೋಟೆ ತಾಲೂಕಲ್ಲಿ ಬರುತ್ತಿದ್ದು ಗಡಿಗನಹಳ್ಳಿ ಗ್ರಾಮದಲ್ಲಿ ಇರ್ತಾರೆ ಇಲ್ಲಿ ಅಷ್ಟಮಿ ದಿನ ತುಂಬಾ ವಿಶೇಷ ಅಷ್ಟಮಿ ಅಂದರೆ ಕಾಲ ಅಷ್ಟಮಿ ಅಂತ ಪೌರ್ಣಮಿ ನಂತರ ಗ್ರಹ ಕಾಲ ಅಷ್ಟಮಿಯ ದಿನದಂದು ಇಲ್ಲಿ ಕುಂಬಕಾಯಿ ಪಾಲಿಸೋದ್ರಿಂದಾಗಿ ತುಂಬಾ ವಿಶೇಷವಾಗಿ ಅವರ ಏನೇ ಇದ್ದರೂ ನೆರವೇರುತ್ತೆ ಖಂಡಿತವಾಗಲೂ ಎಲ್ಲ ಭಕ್ತಾದಿಗಳು ಸರಿ ಭೇಟಿ ಕೊಟ್ಟು ಕುಂಭಕಾಯಿ ಬಣ್ಣ ಹಚ್ಚಿ ನಿಮ್ಮ ಏನೇ ಇದ್ದರೂ ದೇವರ ಹತ್ರ ಕೇಳ್ಕೊಳ್ಳಿ ಖಂಡಿತವಾಗಲೂ ನೆರವೇರುತ್ತೆ